ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनं मे वशमानय स्वाहा ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्यै ॐ नमः शिवाय ॐ श्रीगुरुभ्यो नमः मगिलचर्लवेणुगोपालदत्तात्रेय स्वामिने नमः ॐ नवग्रहाय नमः ॐ शनीश्चराय नमः ॐ शं शनीश्चराय नमः ॐ शं शनीश्चराय नमः ॐ शं शनीश्चराय नमः श्री शनीश्चर सहस्रनाम स्तोत्रम् अस्य श्री शनैश्चर सहस्रनाम स्तोत्र महामन्त्रस्य काश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता शं बीजं नं शक्तिः मं कीलकं शनैश्चर प्रसाद इत्यर्थे जपे विनियोगः करन्यासः शनैश्चराय अंगुष्ठाभ्यां नमः मंदगतये तर्जनीभ्यां नमः अधोत्तजाय मध्यमाभ्यां नमः सौरये अनामिकाभ्यां नमः शुष्कोदराय कनिष्ठिकाभ्यां नमः छायात्मजाय करतलकरपृष्ठाभ्यां नमः हृदयादिन्यासः शनैश्चराय हृदयाय नमः मंदगतये शिरसे स्वाहा अधोक्षजाय शिखायै वषट् सौरये कवचाय हुं शुष्कोदराय नेत्रत्रयाय वौषट् छायात्मजाय अस्राय फट् भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् चापासनो गृध्रधरस्तु नीलः प्रत्यङ्मुखकाश्यपगोत्रजातः सशूलचापेषु गदाधरो व्याव्यात् सौराष्ट्रदेशप्रभवश्च शौरिः नीलाम्बरो नीलवपुगिरीटि रुद्रासनस्थो विकृतानश्च केयूरहारादिविभूषिताङ्गः सदास्तु मे मन्दगतिप्रसन्नः स्तोत्रम् ॐ अमिताभाष्या भाष्यघ हरः अमिताभाष्यघ हरः अशेषदुरितापहः अघोररूपोऽति दीर्घकायो अशेषभयानकः अनंतो अन्नदाता च स्वस्थमूलजपे प्रियः अतिसम्पत्प्रदो अमोघ अन्यस्तुत्य प्रकोपितः अपराजितो अद्वितीयः अतितेजो अभयप्रदः अष्टमस्तोऽञ्जननिभः अखिलात्मा अखिलात्मार्कनन्दनः अतिदारुणाक्षोभ्यः अप्सरोभिप्रपूजितः अभीष्टबलदो अरिष्टमधरो अमरपूजितः अनुग्राह्यो अप्रमेय पराक्रम विभीषणः असाध्ययोगो अखिलदोषज्ञः अपराकृतः अप्रमेयो अतिसुखदः अमराधिपपूजितः अवलोक सर्वनाशः अश्वत्थामद्विरायुधः अपराधसहिष्णुश्च अश्वत्थामसुपूजितः अनन्तपुण्यफलदो अतृप्तोऽतिबलोऽपि च अवलोकात् सर्ववञ्जः अच्छेदकरुणानिधिः अविद्यामूलनाशश्च अक्षय्यफलदायकः आनन्दपरिपूर्णश्च आयुष्कारक एव च आश्रितेष्टार्धवरदः अधिव्याधिहरोऽपि च आनन्दमयानन्दकरो आयुधधारकः आत्मचक्राधिकारी च आत्मस्वच्छपरायणः आयुष्करो आनुपूर्वः आत्मायत्तजगत्त्रयः आत्मनामजपप्रीतः आत्मादिकफलप्रदः आदित्यसम्भवो आर्तिभञ्जनो आत्मरक्षकः आपद्बान्धवानन्दरूपो आयुप्रदोऽपि च आकर्णपूर्णशापश्च आत्मोद्दिष्टद्विजप्रदः
आनुकूल्यो आत्मरूप प्रतिमादान सुप्रियः आत्मा रामो आदिदेवो आपन्नार्तिविनाशनः इंदिरार्चितपादश्च इंद्रभोगबलप्रदः इंद्रदेवस्वरूपश्च इष्टेष्टवरदायकः इष्टापूर्तिप्रदो इंदुमतीष्टवरदायकः इंदिरारमणप्रीतः इंद्रवंशनुपार्चितः इहामुत्रेष्टबलदा इंदिरारमणार्चितः इंद्रियो ईश्वरप्रीतः ईशणात्रयवर्जितः उमास्वरूप उद्बोध्यः उशना उत्सवप्रियः उमादेव्यर्चन प्रीतः उच्चसो उच्चस्थोच्चफलप्रदः गुरुप्रकाशो उच्चस्थयोगदः गुरुपराक्रमः ऊर्ध्वलोकादिसञ्चारी ऊर्ध्वलोकादिनायकः ऊर्ध्वस्वे ऊनपादश्चारूरुकाराक्षरपूजितः ऋषिप्रोक्तपुराणज्ञः ऋषिभिः परिपूजितः ऋग्वेदवञ्जो रुद्रो रुद्रूपी रुजुमार्गप्रवर्तकः लुलितोद्धारको लूतभवपाशप्रभञ्जनः लूकाररूपको लब्धधर्ममार्गप्रवर्तकः एकाधिपत्यसाम्राज्यप्रदो येनौघनाशनः एकपाद्येकैकोनविंशतिमास भुक्तिदः एकोनविंशतिवर्षदशो येनाङ्गपूजितः ऐश्वर्यप्रदो फलदो ऐन्द्र ऐरावत सुपूजितः ओङ्कारजपसुप्रीता ओङ्कारपरिपूजितः ओङ्कारबीजो औदार्यहस्तो औन्नत्यदायकः औदार्यगुण औदार्यशीलो औषधदाकारकः करपङ्कजसन्नद्धधनुश्च करुणानिधिः कालः कठिनचित्तश्च कालमेघसमप्रभः किरीटे कर्मकृत्कारयिता कालसहोदरः कालाम्बरकाकवाहः कर्मटः काश्यपान्वयः कालचक्रप्रभेदी च कालरूपे च कारणः कारिमूर्त्यः कालभर्ता किरीटमुकुटोज्ज्वलः कार्यकारणकालज्ञः काञ्चना भरतान्वितः कालदंस क्रोधरूपः कराळी कृष्णकेतनः कालात्मा कालकर्ता च कृतान्तः कृष्णगोप्रियः कालाग्निरुद्ररूपश्च काश्यपात्मजसम्भवः कृष्णवर्णयश्चैव कृष्णगोक्षीरसुप्रियः कृष्णगोघृतसुप्रीतः कृष्णगोधजेषु प्रियः कृष्णगावैकचित्तश्च कृष्णगोदानसुप्रियः कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः कृष्णगोग्रासचित्तस्य सर्वपीडानिवारकः कृष्णगोदानशान्तस्य सर्वशान्तफलप्रदः कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदः कृष्णगोरक्षणस्य सर्वाभीष्टफलप्रदः कृष्णगावप्रियश्चैव कपिलापशुषु प्रियः कपिलाक्षीरपानस्य सोमपानफलप्रदः कपिलादानसुप्रीतः कपिलाद्यहुतप्रियः कृष्णश्च कृत्तिकान्तस्थः कृष्णगोवत्ससुप्रियः कृष्णमाल्याम्बरधरः कृष्णवर्णतनूर्वः कृष्णकेतो कृष्णदेहः कृष्णाम्बरप्रियः क्रूरचेष्टक्रूरभावः क्रूरदंशकुरूपि च कमलापतिसंसेव्यः कमलोद्भवपूजितः कामितार्थप्रदः कामधेनुपूजनसुप्रियः कामधेनुसमाराध्यः कृपायुषविवर्धनः कामधेन्वैकचित्तश्च कृपराजसुपूजितः कामदोग्धाजबुद्धश्च कुरुवंशसुपूजितः कृष्णाङ्गमैषीदोग्धा कृष्णेन कृतपूजनः कृष्णाङ्गमैषीदानप्रियः कोणस्य एव च कृष्णाङ्गमैषीदानलोलुपः कामपूजितः क्रूरावलोकनात् सर्वनाशः कृष्णाङ्गदप्रियः अज्योतखण्डनः खड्गधरः केचरपूजितः खरांसुतनयश्चैव खगानां प्रतिवाहनः गोसवासक्तहृदयो गोचरस्थानदोषहृत् गृहरास्याधिपश्चैव गृहराजमहाबलः रुद्रबाहो गृहपतिर्गोचरो गानलोलुपः घोरो
घोर्घर्मो घनतमो घर्मी घनकृपान्वितः घननीलाम्बरधरो ज्ञान्यान्दरो ज्ञादिवर्णा सुसंहितः चक्रवर्ती समाराध्य चंद्रमत्य समर्चितः चंद्रमत्यातिहारी च चराचर सुखप्रदः चतुर्भुजश्चापहस्तश्चरा हस्तश्चराचराहितप्रदः छायापुत्रश्च पापपुत्रश्चत्रधरश्चाया देवी सुतस्तदा जयप्रदो जगन्नीलो जपतां सर्वसिद्धिदः जपवेद्वस्ता विमुखो जम्भारि परिपूजितः जम्भारि वन्द्यो जयदो जगज्जनमनोहरः जगत्त्रय प्रकुपितो जगत्त्राणपरायणः जयो जय पद्मजयप्रदश्चैव जगदानन्दकारकः ज्योतिश्च ज्योतिषां श्रेष्ठो ज्योतिश्शास्त्रप्रवर्तकः जर्जरीकृतदेहश्च जल्लजीवाद्यसुप्रियः ज्ञानमूर्ति ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः ज्ञानप्रबोधकश्चैव ज्ञानदृष्टावलोकितः टङ्किताखिललोकश्च टङ्कितैन स्तमो रविः टङ्कारकारकश्चैव टङ्कृतोटाष्ठाम्भदप्रियः ठकारमय सर्वस्वस्तकारकृतपूजितः धक्कावाद्यप्रीतिकरो धमरुकप्रियः डम्बरप्रभवो डम्भो धक्कानादप्रियङ्करः धाकिनी शाकिनी भूत सर्वोपद्रवकारकः धाकिनी शाकिनी भूत सर्वोपद्रवनाशकः धकाररूपो धाम्बीको नकारजपसुप्रियः नकारमयमन्त्रार्धः नकारैकशिरोमणिः नकारवचनानन्दः नकारकरुणामयः नकारमय सर्वस्वः नकारैकपरायणः तज्जने द्रुतमुद्रश्च तपसां फलदायकः त्रिविक्रमनुतश्चैव त्रयीमयवपुर्धरः तपस्वी तपसा दग्धदेहस्ताम्राधरस्तदा त्रिकालवेदितव्यश्च त्रिकालमतितोषितः तुलोच्छयस्त्रासकरस्तिलतैलप्रियस्तदा तिलान्नसन्तुष्टा मत्यन्तसन्तुष्टमनास्तिलदाना प्रियस्तदा तिलभक्षप्रियश्चैव तिलचूर्णप्रियस्तथा तिलखण्डप्रियश्चैव तिलपोपप्रियस्तथा तिलहोमप्रियश्चैव तापत्रयनिवारकः तिलतर्पणसन्तुष्टा तिलतैलान्नतोषितः तिलैकदत्तहृदयस्तेजस्वी तेजसान्निधिः तेजसादित्यसङ्काशस्तेजोमयवपूर्धरः तत्त्वज्ञस्तत्त्वगस्त्रीवस्त्र तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपोरूपस्तपोमयः तुष्टेदास्वस्तिकृत्तीक्ष्णश्रीमूर्तिस्त्रिगुणात्मकः तिलदीपप्रियश्चैव तस्य पीडानिवारकः तिलोत्तममेनकालीनर्तनप्रिय एव च विभागवस्तवर्गश्च स्थूलरोभास्थिरस्तथा चितस्थायी स्थापकश्च स्थूलसूक्ष्मप्रदर्शकः दशरथार्चितपादश्च दशरथस्तोत्रपोतोषितः दशरथप्रार्थनाक्लुप्ता दुर्भिक्षविनिवारकः दशरथप्रार्थनाक्लुप्ता वरद्वयप्रदायकः दशरथस्वात्मदर्शी च दशरथाभीष्टदायकः योद्भिर्धनुर्धरस्तैव दीर्घश्मश्रोश्मश्रूजटाधरः दशरथस्तोत्रवरदो दशरथाप्सी दशरथाभीप्सितप्रदः दशरथस्तोत्रसन्तुष्टो दशरथेन सुपूजितः द्वादशास्तमजन्मस्थो देवपुङ्गवपूजितः देवदानवदर्पघ्नो दिदं प्रतिमुनिस्तुतः द्वादशस्थो द्वादशात्मा सुतो द्वादश नामभृत् द्वितीयस्थो द्वादशात्का गुरुर्दैवज्ञपूजितः दैवज्ञचित्तवासी च दमयन्त्या सुपूजितः
द्वादशाब्दं तु दुर्भिक्षकारी दुःस्वप्ननाशनः दुराराध्यो दुरादर्शो दमयन्ति वरप्रदः दुष्टदूरो दुराचारशबलो दोषवर्जितः दुःसखो दोषहन्ता च दुर्लभो निर्दुर्गमस्तदा दुःखप्रदो दुःखहन्ता दीप्तरञ्जितदिङ्मुखः दीप्यमानमुखाम्बोजः दमयन्त्याः शिवप्रदः दुर्निरीक्ष्यो दृष्टमात्रदैक्यमण्डलनाशकः द्विजदानैकनिरतो द्विजाराधनतत्परः द्विजसर्वातिहारी च द्विजराजसमर्चितः द्विजदानैकचित्तश्च द्विजराजप्रियङ्करः द्विजो द्विजप्रियश्चैव द्विजराजेष्टदायकः द्विजरूपो द्विजश्रेष्ठो दोषदो दुःसहोऽपि च देवादिदेवो देवेशो देवराज सुपूजित देवराजेष्टवरदो देवराज प्रियंकरः देवादिवंदितो दिव्या तनुर्देवसिका बलिः देवगान प्रियश्चैव देवदेशिक पुंगवः दिग्विजात्मज समाराध्यो ध्येयो धर्मी धनुर्धरः धनुष्मान् धनदाता च धर्माधर्म विवर्जितः धर्मरूपो धनुर्दिव्यो धर्मशास्त्रात्मचेतनः धर्मराज प्रियकरो धर्मराज सुपूजितः धर्मराजेष्टवरदो धर्माभीष्टबलप्रदः नित्यतृप्तस्वभावश्च नित्यकर्मरतस्तदा निजपीडातिहारी च निजभक्तेष्टदायकः निर्मांसदेहो नीलश्च निजस्तोत्रबहुप्रियः नळस्तोत्रप्रियश्चैव नळराजसुपूजितः नक्षत्रमण्डलगतो नमतां प्रियकारकः नित्याचितपदाम्भोजो निजाज्ञापरिपालकः नवग्रहवरो नीलवपुर्नळकरार्चितः नळप्रियानन्दितश्च नळक्षेत्रनिवासकः नळपागप्रियश्चैव नळपद्मञ्जनाक्षमः नळसर्वातिहारी च नळीनात्मार्धपूजितः निपाटवीनिवासश्च नळाभीष्टवरप्रदः नळतीर्थसकृत्स्नान सर्वपीडानिवारकः नळीशदर्शनस्यासु साम्राज्यपदवीप्रदः नक्षत्रराश्याधिपश्च नीलध्वजविराजितः नित्ययोगरतश्चैव नवरत्नविभूषितः नवदा भज्यदेहश्च नवीकृतजगत्त्रयः नवग्रहाधिपश्चैव नवाक्षरजपप्रियः नवात्मा नवचक्रात्मा नवतत्त्वाधिपस्तदा नवोदनप्रियश्चैव नवध्यानप्रियस्तदा निष्कटङ्को निःस्पृहश्च निरपेक्षो निरामयः नागराजाद्युतपदो नागराजप्रियङ्करः नागराजेष्टवरदो नागाभरणभूषितः नागेन्द्रगाननिरतो नानाभरणभूषितः नवमित्रस्वरूपश्च नानाश्चर्यविदायकः नानाद्वीपादिकर्ता च नानालिपिसमावृतः नानारूपजगत्स्रष्टा नानारूपजनाश्रयः नानालोकाधिपश्चैव नानाभाषाप्रियस्तदा नानारूपाधिकारी च नवरत्नप्रियस्तदा नानाविचित्रवेषाढ्यो नानाचित्रविधायकः नीलजीमूतसङ्कासो नीलमेघसमप्रभः नीलाञ्जनचयप्रख्यो नीलवस्त्रधारप्रियः नीचभाषाप्रचारज्ञो नीचे स्वल्पफलप्रदः नानागमविधानज्ञो नानानृपसमावृतः नानावर्णाकृतिश्चैव नानावर्णस्वरात्तवः नागलोकान्तवासी च नक्षत्रत्रयसंयुतः नभादिलोकसम्भूतो नामस्तोत्रबहुप्रियः नामपारायणप्रीतो नामार्चनवरप्रदः नामस्तोत्रैकचित्तश्च नानारोगार्तिभञ्जनः नवग्रहसमाराध्यो नवग्रहभयापहः नवग्रहसुसम्पूज्यो नानावेदसुरक्षकः नवग्रहादिराजश्च नवग्रहजपप्रियः नवग्रहमयज्योतिर्नवग्रहवरप्रदः
नवग्रहाणामधिपो नवग्रहसुपीडितः नवग्रहाधीश्वरश्च नवमाणिक्यशोभितः परमात्मा परब्रह्म परमैश्वर्यकारणः प्रपन्नभयहारी च प्रमत्तासुरशिक्षकः प्रासकस्तः पंगुपादः प्रकाशात्मा प्रतापवान् पावनपरिशुद्धात्मा पुत्रपौत्रप्रवर्धनः प्रसन्नात् सर्वसुखदः प्रसन्नेक्षण एव च प्रजापत्यः प्रियकरः प्रणतेक्षितराज्यदः प्रजानां जीवहेतुश्च प्राणिनां परिपालकः प्राणरूपी प्राणधारी प्रजानां हितकारकः प्राज्ञ प्रशांत प्रज्ञावान् प्रजारक्षणदीक्षितः प्रावृषेण्य प्राणकारी प्रसन्नोत्सववन्दितः प्रज्ञानिवासहेतुश्च पुरुषार्थैकसाधनः प्रजाकरप्रातिकूल्यः पिङ्गलाष्टप्रसन्नदीः प्रपञ्चात्मा प्रसजिता पुराणपुरुषोत्तमः पुराणपुरुषश्चैव पुरुहूतप्रपञ्चधृत् प्रतिष्ठितप्रीतिकरः प्रियकरी प्रयोजनः प्रीतिमान् प्रवरस्तुत्यः पुरूरवसमर्चितः प्रपञ्चकारी पुण्यश्च पुरुहूतसमर्चितः पाण्डवादिषु संसेव्यः प्रणवः पुरुषार्धदः पयोदसमवर्णश्च पाण्डुपुत्राट्टिवञ्जनः पाण्डुपुत्रेष्ठदाता च पाण्डवानां हितङ्करः पञ्चपाण्डवपुत्राणां सर्वाभीष्टफलप्रदः पञ्चपाण्डवपुत्राणां सर्वारिष्टनिवारकः पाण्डुपुत्राद्यर्चितश्च पूर्वजश्च प्रपञ्चभृत् परचक्रप्रभेदी च पाण्डवेषु वनप्रदः परब्रह्मस्वरूपश्च पराज्ञा परिवर्जितः परात्परः पाशहन्ता परमाणुप्रपञ्चकृत् पातङ्गे पुरुषाकारः परशम्भुसमुद्भवः प्रसन्नात् सर्वसुखदः प्रपञ्चोद्भवसम्भवः प्रसन्नः परमोदारः पराहङ्कारभञ्जनः परमकारुण्यः परब्रह्ममयस्तदा प्रपन्नभयहारी च प्रणतार्तिहरस्तदा प्रसादकृत् प्रपञ्चश्च पराशक्तिसमुद्भवः प्रधानपावनश्चैव प्रशान्तात्मा प्रभाकरः प्रपञ्चात्मा प्रपञ्चोपशमनः पृथ्वीपतिः परशुरामसमाराध्यः परशुरामवरप्रदः परशुरामचिरञ्जीविप्रदः परमपावनः परमहंसस्वरूपश्च परमहंससुपूजितः पञ्चनक्षत्राधिपश्च पञ्चनक्षत्रसेवितः प्रपञ्चरक्षितश्चैव प्रपञ्चस्य भयङ्करः फलदानप्रियश्चैव फलहस्तफलप्रदः फलाभिषेकप्रियश्च फल्गुणश्च वरप्रदः पुटच्छमित पापौघः फल्गुनेन प्रपूजितः फणिराजप्रियश्चैव उल्लाम्बुजविलोचनः बलिप्रियो बलिबभ्रुर्ब्रह्म विष्णीशक्लेशकृत् ब्रह्म विस्मीतरूपश्च ब्रह्मचक्रादिदुर्लभः वासदक्ष्या प्रमेयाङ्गो बिभ्रत्कवचकुण्डलः बहुश्रुतो बहुमतिर्ब्रह्मण्यो ब्राह्मणप्रियबलप्रमदनो ब्रह्मा बहुरूपो बहुप्रदः बालार्कद्युतिमान् बालो बृहद्वक्षो बृहत्तनुः ब्रह्माण्डभेदकृत्यैव भक्तसर्वार्थसाधकः भव्यो भोक्ता भीतिकृश्च भक्तानुग्रहकारकः भीषणो वैट्यकारी च भूसुरादिसुपूजितः भोगभाग्यप्रदश्चैव भस्मीकृतजगत्त्रयः भयानको भानुसूनो भूतिभूषितविग्रहः भास्वद्रतो भक्तिमतां सुलभो भ्रुकुटीमुखः भवभूतगणैस्तुत्यो भूतसङ्गसमावृतः भ्राजिष्णुर्भगवान् भीमो भक्ताभीष्टवरप्रदः भवभक्तैकचित्तश्च भक्तिगीतस्तवोन्मुखः भूतसन्तोषकारी च भक्तानां चित्तशोधकः भक्तिगम्यो भयहरो भावज्ञो भक्तसुप्रियः भूतिदो भूतिकृद्बोध्यो भूतात्मा भुवनेश्वरः मन्दो मन्दगतिश्चैव मासमेव प्रपूजितः मुचुकुन्दसमाराज्यो मुचुकुन्दवरप्रदः
मुचुकुन्दार्चितपदो महारूपो महायशाः महाभोगे महायोगी महाकायो महाप्रभुः महेशो महदैश्वर्यो मन्दारकुसुमप्रियः महाकृतुर्महामानी महाधीरो महाजयः महावीरो महाजान्तो मण्डलस्थो महाद्युतिः महासुतो महोदारो महनीयो महोदयः मैथिली वरदायी च मार्ताण्डस्य द्वितीयजः मैथिली प्रार्थना क्लुप्ता दशकण्ठशिरोपहृत् मरामर हराराध्यो महेन्द्रादिशुभो सुरार्चितः महारथो महावेगो मणिरत्नविभूषितमेषनीचो महाघोरो मोहो महाशौर्यर्मनोप्रियः महादीर्घो महाग्रासो महदैश्वर्यदायका महादुष्को महारौद्रो मुक्तिमार्गप्रदर्शक मकरकुम्भाधिपश्चैव मृकण्डुतनयार्चितः मन्त्राधिष्ठानरूपश्च मल्लिका कुसुमप्रियः महामन्त्रस्वरूपश्च महायन्त्रस्थितस्तदा महाप्रकाशादि महाप्रकाशिते प्रकाश दिव्यात्मा महादेव प्रियस्तदा महाबलि समाराध्यो महर्षि गणपूजितः मंदचारी महामाये माषदान प्रियस्तदा माषोदन प्रीतचित्तो महाशक्तिर्महागुणः यशस्करो योगदाता यज्ञाङ्गोऽपि योगेन्दरः योगे योगेश्चयां यश्च योगरूपे युगाधिपः यज्ञब्रोद्यजमानश्च योगो योगविदाम्बरः यक्षराज्यसवेतालकूष्माण्डादिप्रपूजितः यमप्रत्यधिदेवश्च युगपद्भोगदायकः योगप्रियो योगयुक्तो यज्ञरूपो युगान्तकृत् रघुवंशरमाराज्यो रौद्रो रौद्राकृतिस्तदा रघुरन्दन सल्लापो रघुप्रोक्तजपप्रियः रौद्ररूपी रथरूढो राघवेश्वरप्रदः रथी रौद्राधिकारी च राघवेन समर्चितः रोषात् सर्वस्वहारी च राघवेन रुपूजितः राशिद्वयाधिपश्चैव रघुभिः परिपूजितः राज्यभूपारकश्चैव राजराजेन्द्रवन्दितरत्नकेयूरभूषाढ्योरमानन्दनवन्दितः रघुपौरुषसन्तुष्टो रघुस्तोत्र बहुप्रियः रघुवंशनृपै पूज्यो रानन्मञ्जीरणोपरः रविनन्दन राजेन्द्रो रघुवंशप्रियस्तदा लोहजप्रतिमादानप्रियो लावण्यविग्रहः लोकचूडामणिश्चैव लक्ष्मीवाणी स्तुतिप्रियः लोकरक्षो लोकशिष्टो लोकलोचनरञ्जितः लोकाध्यक्षो लोकवञ्जो लक्ष्मणाग्रजपूजितः वेदवेद्यो वज्रदेहो वज्राङ्कुशधरस्तदा विश्ववञ्जो विरूपाक्षो विमलाङ्गविराजितः विश्वस्तो वायसारूढो विशेषसुखकारकः विश्वरूपे विश्वगोप्ता विभावसु सुतस्तदा विप्रप्रियो विप्ररूप विप्राराधनतत्परः विशालनेत्रो विशिको विप्रदान बहुप्रियः विश्वसृष्टिसमुद्भूतो वैश्वानरसमद्युतिः विष्णुर्विरिञ्चिर्विश्वेशो विश्वकर्ता विशाम्पतिः विराधाधारचक्रस्थो विश्वभोग् विश्वभावनः विश्वव्यापारहेतुश्च वक्रक्रूरविवर्जितः विश्वोद्भवो विश्वकर्मा विश्वसृष्टिविनायकः विश्वमूलनिवासी च विश्वचित्रविधायकः विश्वाधारविलासी च व्यासेन कृतपूजितः विभीषणे च वरदो वाञ्छितार्थप्रदायक विभीषणसमाराज्यो विशेषसुखदायकः विषमाव्ययास जन्मस्थो अप्येकादश परप्रदः वासवात्मज सुप्रीतो वसुदो वासवाच्यतः विश्वत्राणैकनिरतो वाङ्मनोतीतविग्रहः विरान्मन्दिरमूलस्थो वलीमुखसुखप्रदः विपासो विगतान्तको विकल्पपरिवर्जितः वरिष्ठो वरदो वञ्जो विचित्राङ्गो विरोचनः शुष्कोदर शुक्लवपुः कान्तरूपे शनैश्चरः शूलीशरण्यशान्तश्च शिवायामप्रियङ्करः शिवभक्तिमतां कृष्णसूलभानि शुचिप्रियः श्रुतिस्मृतिपुराणज्ञः श्रुतिजालप्रबोधकः
श्रुतिपारगसम्पूज्यः श्रुतिश्रवणलोलुपः श्रुत्यन्तर्गतमर्मज्ञः श्रुत्येष्टवरदायकः श्रुतिरूपश्रुतिप्रीतः श्रुतीप्सितबलप्रदः श्रुते श्रुतः शान्तमूर्ति श्रुतिश्रवणकीर्तनः शमीमूलनिवासी च शमीकृतबलप्रदः शमीकृतमहाघोरः शरणागतवत्सलः शमीतरुत्सर्वस्वरूपश्च शिवमन्त्रज्ञमुक्तिदः शिवागमैकनिलयः शिवमन्त्रजपप्रियः शमीपत्रप्रियश्चैव शमीपन्नसमर्चितः यतोपनिषदस्तुत्यः काञ्चादिगुणभूषितः काञ्चादिषड्गुणोपेतः शङ्खवाद्यप्रियस्तदा श्यामरक्तसितज्योतिः रुद्रपञ्चाक्षरप्रियः श्रीहालास्य क्षेत्रवासी श्रीमां शक्तिधरस्तदा षोडशद्वयसम्पूर्णलक्षणषण्मुखप्रियः षड्गुणैश्वर्यसंयुक्तः षडाङ्गावरणोज्ज्वलः षडक्षरस्वरूपश्च षट्चक्रोपरि संस्थितः षोडशी षोडशान्तश्च षट्शक्ति व्यक्तमूर्तिमान् षड्भावरहितश्चैव षडङ्गश्रुतिपारगः षट्कोणमध्यनिलयः षट्चास्रस्मृतिपारगः स्वर्णेन्द्रनीलमकुटः सर्वाभीष्टपदप्रदायकः सर्वात्मा सर्वदोषग्नः सर्वगर्वप्रभञ्जनः समस्तलोकाभयदः सर्वदोषाङ्गनाशकः समस्तभक्तसुखदः सर्वदोषनिवर्तकः सर्वनाशक्षमः सौम्यः सर्वक्लेशनिवारकः सर्वात्मा सर्वधातुस्सः सर्वपीडानिवारकः सर्वरूपी सर्वकर्मा सर्वज्ञ सर्वकारकः सुकृति सुलभश्चैव सर्वाभीष्टबलप्रदः सूर्यात्मजः तथा तुष्टः सूर्यवंशप्रदीपनः सप्तदीपाद्वीपाधिपश्चैव सुरासुरभयङ्करः सर्वसंक्षोभहारी च सर्वलोकहितङ्करः सर्वौदार्यस्वभावश्च सन्तोषस्तकलेष्ठदः समस्तऋषिभिस्तुत्यः समस्तगणपावृतः समस्तगणसंसेव्यः सर्वारिष्टविनाशनः सर्वसौख्यप्रदाता च सर्वव्याकुलनाशनः सर्वसंक्षोभहारी च सर्वारिष्टबलप्रदः सर्वव्याधिप्रशमनः सर्वमृत्युनिवारकः सर्वानुकूलकारी च सौन्दर्यं मृदुभाषितः सौराष्ट्रदेशोद्भवश्च क्षेत्रेष्टवरप्रदः सोमयाजिसमाराज्यः सीताभीष्टवरप्रदः सुखासनोपविष्टश्च तज्जः पीडानिवारकः सौदामनीसन्निभश्च सर्वानुल्लङ्घ्यशासनः सूर्यमण्डलसञ्चारी संहारास्त्रनियोजितः सर्वलोकक्षयकरः सर्वारिष्टविदायकः सर्वव्याकुलकारी च सहस्रज जपसुप्रियः सुखासनोपविष्टश्च संहारास्त्रप्रदर्शितः सर्वालङ्कारसंयुक्ता कृष्णगोदानसुप्रियः सुप्रसन्नसुरश्रेष्ठ सुघोषः सुखदः सुहृत् सिद्धार्थसिद्धसङ्कल्पः सर्वज्ञ सर्वदः सुखी सुग्रीवसुधृतिसारः सुकुमारः सुलोचनः सुव्यक्तसच्चिदानन्दः सुवीरः सुजनाश्रयः हरिश्चन्द्रसमाराज्यो हेयोपाधेयवर्जितः हरिश्चन्द्रेष्ठहरदो वरदो हरिश्चन्द्रेष्ठवरदो हंसमन्त्रादिसंस्तुतः हंसवाहसमाराध्यो हंसवाहपरप्रदः हृद्यो हृष्टो हरिशको हंसो हंसगतिर्गभिः हिरण्यवर्णो हितकृदर्शदो हेमभूषणः हविर्होता हंसगतिर्हंसमन्त्रादिसंस्तुतः हनूमदक्षितपदो हलदृत्पूजितः सदा क्षेमदक्षेमकृच्छेभ्यः क्षेत्रज्ञक्षामवर्जितः क्षुद्रघ्नः शान्तिदः क्षेमः क्षितिभूषः क्षमाश्रयः क्षमादरः क्षयद्वारो नाम्नामस्तसहस्रकं वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति तस्मात् सर्वप्रयत्नेन नियमेन जपेक्षुदेः इति श्रीशनैश्चर सहस्रनामस्तोत्रं सम्पूर्णं
ఓం శం శనీశ్చరాయ నమః. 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 శని అష్టోత్తర శతనామ స్తోత్రం మధ్య కరిష్యే నమః. ఓం శనైశ్చరాయ శాంతాయ సర్వాభీష్టప్రదాయినే శరణ్యాయ వరేణ్యాయ సర్వేశాయ నమో నమః. సౌమ్యాయ సురవంజాయ సురలోకవిహారిణే సుఖాసనోపవిష్టాయ సుందరాయ నమో నమః. ఘనాయ ఘనరూపాయ ఘనాభరణధారిణే ఘనసార విలేపాయ కజ్యోతాయ నమో నమః. మందాయ మందచేష్టాయ మహనీయ గుణాత్మనే మత్స్యపావనపాదాయ మహేశాయ నమో నమః. ఛాయాపుత్రాయ శర్వాయ శరతూణీరధారిణే చరస్థిర స్వభావాయ చంచలాయ నమో నమః. నీలవర్ణాయ నిత్యాయ నీలాంజనైభాయ చ నీలాంబర విభూషాయ నిశ్చలాయ నమో నమః. వేద్యాయ విధిరూపాయ విరోధాధార భూమయే వేదాస్పద స్వభావాయ వజ్రదేహాయ తే నమః. వైరాగ్యదాయ వీరాయ వీతరోగవయాయ చ విపత్పరంపరేశాయ విశ్వవంజాయ తే నమః. గృధ్నవాహాయ గూఢాయ కూర్మాంగాయ కురూపిణే ఉచితాయ గుణాఢ్యాయ గోచరాయ నమో నమః. అవిద్యామూలనాశాయ విద్యాస్వరూపిణే ఆయుష్యకారణాయ ఆపదుద్ధర్తే చ నమో నమః. విష్ణుభక్తాయ వసినే వివిధాగమవేదినే వేదస్వచ్చాయ వంజాయ విరూపాక్షాయ తే నమః. వరిష్టాయ గరిష్టాయ వజ్రాంకుశధరాయ చ వరదామయ హస్తాయ వామనాయ నమో నమః. జ్యేష్ఠాపతే పత్ని సమేతాయ శ్రేష్టాయ మితభాషిణే అష్టౌగనాశకర్యాయ పుష్పితాయ నమో నమః. స్తుత్యాయ స్తోత్రగమ్యాయ భక్తివశ్యాయ భానవే భానుపుత్రాయ భవ్యాయ పావనాయ నమో నమః. ధనుర్మండల సంస్థాయ దానదాయ ధనుష్మతే ధనుప్రకాశదేహాయ తామసాయ నమో నమః. అశేషజనవంజాయ విశేషబలదాయినే వశీకృతజనేశాయ పశూనాం పతయే నమః. ఖేచరాయ ఖగేశాయ ఘననీలాంబరాయ చ కాఠిన్యమానసాయ గణస్తుత్యాయ తే నమః. నీలఛత్రాయ నిత్యాయ నిర్గుణాయ గుణాత్మనే నిరామయాయ నింజాయ వందనీయాయ తే నమః. ధీరాయ దివ్యదేహాయ దీనాట్యహరణాయ చ దైన్యనాశకరాయార్యజనగణ్యాయ తే నమః. క్రూరాయ క్రూరచేష్టాయ కామక్రోధకరాయ చ కాళత్రపుత్రశత్రుత్వకారణాయ నమో నమః. పరిపోషిత భక్తాయ పరమీతిహరాయ చ భక్తసంగమనోవేష్టబలదాయ నమో నమః. యత్తం శనిశ్చరాయేదం నామ స్తోత్రం శతం ప్రత్యహం ప్రజపన్మర్త్యో దీర్ఘమాయుర్నవాప్నుయాతి. శ్రీ శని అష్టోత్తర శతనామ స్తోత్రం ఒకటో భాగం సంపూర్ణం. అద రెండవ భాగం శని అష్టోత్తర శతనామ స్తోత్రం రెండవ భాగం. సౌరిశ్చనైశ్చర కృష్ణో నీలోత్పల నిపశ్యని శుష్కోదరో విశాలక్షో దుర్నిరీక్షోన్వేషణః. యతికంఠనిభో నీలశ్చాయా హృదయనందనః. కాలదృష్టి కోటరాక్షస్థూలరో బావలీముఖః. దీర్ఘో నిర్మాంసగాత్రస్థో శుష్కో ఘోరో భయానకః. నీలాంశు క్రోధనో రౌద్రో దీర్ఘశ్మశ్రోర్జటాధరః. మందో మందగతి ఖందో అతృప్తః సంవర్తకో యమః. గ్రహరాజకరాళీ చ
सूर्यपुत्रो रवि शशि कुशो बुधो गुरु काव्यो भानुज सिंहिका सुतः हेतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तदा अशे मरुत्कुबेरश्च ईशानसुरात्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतश्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहक्रीडाहरश्चान्तो नक्षत्रेशो ग्रहेश्वरः हिरासनस्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालकालात्मा कालकालकः आदित्य बहिर्दाता च मृत्युरादित्यसन्नन्दनः शतभेद्रोक्षदयिता त्रयोदशी तिथिप्रियः सिद्ध्यात्मकस्थितिगढो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिप्रभुः दिवे पुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासः क्रियासिन्धोर्नीलाञ्जन नीलाञ्जनक्षयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतनाम्नां सौरेयश्च सुतस्य यः पठेन्नित्यं तस्य पीडा अमस्तानस्य चेतनस्य ध्रुवम् इति श्रीभविष्यपुराणे श्रीशनीश्चरस्तोत्रशतनामस्तोत्रं सम्पूर्णम्। ॐ शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। ॐ शनैश्चराय नमो शान्ताय नमो सर्वाभीष्टप्रदाय नमो शरण्याय नमो वरेण्याय नमः। ओम सर्वेशाय नमः। ओम सौम्याय नमः। ओम सर्वंजाय नमः। ओम सर्वलोकविहारिणे नमः। ओम सुखासनोपविष्टाय नमः। ओम सुंदराय नमः। ओम घनाय नमः। ओम घनरूपाय नमः। ओम घनाभरणधारिणे नमः। ओम घनसारविलेपाय नमः। ओम कज्योताय नमः। ओम मंदाय नमः। ओम दचेष्टाय नमः। ओम महनीय गुणात्मने नमः। ओम मध्यपावनपादाय नमः। ओम महेशाय नमः। छायापुत्राय नमः। सर्वाय नमः। ओम शरसूणीरधारिणे नमः। ओम जरस्थिरा स्वभावाय नमः। ओम चञ्चलाय नमः। ओम नीलवर्णाय नमः। ओम नित्याय नमः। ओम नीलाञ्जननिभाय नमः। ओम नीलाम्बरविभूषाय नमः। निश्चलाय नमः। वेद्याय नमः। विद्रूपाय नमः। ओम विरोधाधारभूमये नमः। ओम वेदास्पद स्वभावाय नमः। ओम वज्रदेहाय नमः। वैराग्यदाय नमः। ओम वीराय नमः। वीतरोगभयाय नमः। ओम विपत्परपरेशाय नमः। ओम विश्वभंजाय नमः। ओम क्रोधावाहाय नमः। ओम घोड़ाय नमः। कूर्मांगाय नमः। गोरूपिणे नमः। ओम कुचिताय नमः। ओम गुणाढ्याय नमः। ओम गोचराय नमः। ओम अविद्यामूलनाशनाय नमः। ओम विद्यास्वरूपिण्ये नमः। ओम आयुष्यकारणाय नमः। ओम आपदुद्देष्ट्रे नमः। ओम विष्णुभक्ताय नमः। ओम वशिने नमः। ओम विविधागमवेदिने नमः। ओम यदेष्कुच्चाय नमो वंजाय नमो विरूपट्टाय नमः। विरूपाट्टाय नमो ओम वरिष्ठाय नमो गरिष्ठाय नमो वज्रांकुशधराय नमः। ओम वरदाभयहस्ताय नमो वामनाय नमः। ओम ज्येष्ठापत्नी समेताय नमो श्रेष्ठाय नमो मितवाग्ने नमः। कष्टौगनाशगत्याय नमः। ओम पुष्टिदाय नमो सुत्याय नमो स्तोत्रगम्याय नमः। ओम भक्तिवत्स्याय नमो भानवे नमः। ओम भानुपुत्राय नमः। भव्याय नमः। पावनाय नमः। ओम धनुर्मण्डलसंस्थाय नमो धनदाय नमो धनुष्मते नमः। ओम धनुप्रकाशदेहाय नमो तामसाय नमः। ओम अशेषजनमञ्जाय नमः। ओम विशेषफलदायिने नमः। वशीकृतजनेशाय नमः। ओम पशूनां पतये नमः। केचराय नमो गजेशाय नमो घननीलाम्बराय नमः। ओम काठिन्यमानसाय नमो आर्यगणस्तुत्याय नमः। ओम नीलश्चत्राय नमो। ओम नित्याय नमो। निर्गुणाय नमः। ओम गुणात्मने नमो। निरामयाय नमः। ओम निंजाय नमो। वंदनीयाय नमः। ओम धीराय नमो। दिव्यदेहाय नमः। ओम दीनात्यहरणाय नमः। ओम दैन्यनाशकराय नमः। ओम आर्यजनगण्याय नमो। ओम क्रूराय नमो। क्रूरज्येष्ठाय नमः। ओम कामक्रोधकराय नमो। कालत्रपुत्रशत्रुत्वकारणाय नमः। ओम परिपोषितभक्ताय नमो। ओम परभीतिहराय नमः। ओम भक्तसङ्गमनोभीष्टवरदाय नमः। इति श्रीशनियस्तोत्ररत्नामावलि सम्पूर्णम्। कोणस्तविङ्गलो बभ्रो कृष्णो रौद्रोऽन्तकोयम तैर्शनिश्चिरमन्दप्लादेन संस्तुतः। कोणस्तविङ्गलो बभ्रो कृष्णो रौद्रोऽन्तकोयमः गौरीशनिश्चिरमन्दपिप्पलादेव संस्तुतः। कोणस्तविङ्गलो बभ्रो कृष्णो रौद्रोऽन्तकोयमः गौरीशनिश्चिरं मन्दः पिप्पलादेन संस्तुतः।
कोणस्थपिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः ऐरिशनेश्चरं मन्दविप्पलादेन संस्तुतः कोणस्थपिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः ऐरिशनेश्चरं मन्दफलादेन संस्तुतः कोणस्थपिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः ऐरिशनेश्चरं मन्दफलादेन संस्तुतः कोणस्थपिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः ऐरिशनेश्चरं मन्दफलादेन संस्तुतः कोणस्थपिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः शौरिशनिश्चरं मन्दोत्पलादेन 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 संस्तुतः कोणस्थपिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः शौरिशनिश्चरमन्दोत्पलादेन संस्तुतः कोणस्थपिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः शौरिशनिश्चरमन्दोत्पलादेन संस्तुतः अथ श्रीशनिश्चरस्तोत्रनामावళి రెండవ భాగం మధ్య కరిష్యే నమః ఓం సౌరయే నమః ఓం శనిశ్చరాయ నమః ఓం కృష్ణాయ నమః ఓం నీలోత్పలనిభాయ నమః ఓం శనయే నమః ఓం శుష్కోదరాయ నమః ఓం విశాలాక్షాయ నమః ఓం ధన్యరేక్షాయ నమః ఓం విభీషణాయ నమః ఓం శితికంఠనిభాయ నమః ఓం నీలాయ నమః ఓం ఛాయాహృదయానందనాయ నమః ఓం కాలదంశ్రయే నమః కాలదృష్టయే నమః ఓం కోటరాక్షాయ నమః ఓం సౌరవావళీముఖాయ నమః ఓం దీర్ఘాయ నమః ఓం నిర్మాంసగాత్రాయ నమః ఓం శుష్కాయ నమః ఓం ఘోరాయ నమః భయానకాయ నమః ఓం నీలాంశవే నమః ఓం క్రోధనాయ నమః ఓం రౌద్రాయ నమః దీర్ఘశ్రవే నమః ఓం జటాధరాయ నమః ఓం మందాయ నమః ఓం మందగతయే నమః ఓం కంజాయ నమః అతృప్తాయ నమః ఓం వర్తగాయ నమః యమాయ నమః ఓం గ్రహరాజాయ నమః ఓం कराळ्ये नमः सूर्यपुत्राय नमः ओं रवये नमः ओं शैशने नमः ओं कुजाय नमः ओं बुधाय नमः गुरवे नमः ओं काव्याय नमः ओं भानुजाय नमः ओं किम्मिकासुताय नमः ओं केतवे नमः ओं देवपते नमः ओं बाहवे नमः ओं कृतान्ताय नमः ओं नैऋतये नमः ओं शैशने नमः ओं मरुते नमः ओं कुबेराय नमः ईशानाय नमः सुराय नमः आत्मभुवे नमः विष्णवे नमः हराय नमः गणपते नमः कुमाराय नमः कामाय नमः ईश्वराय नमः कर्त्रे नमः हत्रे नमः पालयित्रे नमः पालयित्रे नमः ओं राज्येशाय नमः राज्यदायकाय नमः ओं छायासुताय नमः ओं श्यामलांगाय नमः ओं धनहत्रे नमः ओं धनप्रदाय नमः ओं कूर्मकर्मविधात्रे नमः ओं सर्वकर्मावरोधकाय नमः ओं तुष्टाय नमः मृष्टाय नमः ओं कामरूपाय नमः कामदाय नमः ओं रविनंदनाय नमः ग्रहपीडाहराय नमः ओं शांताय नमः ओं नक्षत्रेशाय नमः ओं ग्रहेश्वराय नमः ओं शिरासनाय नमः ओं चिरगतये नमः ओं महाकायाय नमः महाबलाय नमः महाप्रभाय नमः ओं महाकालाय नमः कालात्मने नमः कालकालाय नमः आदित्य ओं आदित्य भयवदात्रे नमः ओं मृत्यवे नमः ओं आदित्यनंदनाय नमः ओं शतवेद्रुक्षदैत्रे नमः ओं त्रयोदशीतिथिप्रियाय नमः ओं तिथ्यात्मकाय नमः ओं तिथिगणगाय नमः ओं नक्षत्रगणनायकाय नमः ओं योगराशिने नमः ओं मुहूर्तात्मकर्त्रे नमः ओं जनपतये नमः प्रभवे नमः ओं श्रीमे पुष्पप्रियाय नमः ओं श्यामाय नमः ओं त्रैलोक्यवैदायकाय नमः ओं नीलवासाय नमः ओं क्रियासिन्धवे नमः ओं नीलाञ्जनचयच्छवये नमः ओं सर्वरोगहराय नमः ओं देवाय नमः ओं सिद्धदेवगणस्तुत्याय नमः यस्य श्रीशनिश्चरस्तोत्रनामावళి सम्पूर्णम् ओं शं शनिश्चराय नमः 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 ओं शं शनिश्चराय नमः
ఓం శం శనిశ్చరాయ నమః. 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 నీలాంజనసమాభాసం రవిపుత్రం యమాగ్రజం ఛాయామార్తాండసంభూతం తం నమామి శనిశ్చరం. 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 ఓం నీలాంబరాయ విద్మహే సూర్యపుత్రాయ ధీమహి తన్నో సౌరి ప్రచోదయాత్. ఓం నీలాంబరాయ విద్మహే సూర్యపుత్రాయ ధీమహి తన్నో సౌరి ప్రచోదయాత్. ఓం నీలాంబరాయ విద్మహే సూర్యపుత్రాయ ధీమహి తన్నో సౌరే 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 ప్రచోదయాత్. ఓం నీలాంబరాయ విద్మహే సూర్యపుత్రాయ ధీమహి తన్నో సౌరి ప్రచోదయాత్. ఓం నీలాంబరాయ విద్మహే సూర్యపుత్రాయ ధీమహి తన్నో సౌరి ప్రచోదయాత్. ఓం నీలాంబరాయ విద్మహే సూర్యపుత్రాయ ధీమహి తన్నో సౌరే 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 ప్రచోదయాత్. ఓం నీలాంబరాయ విద్మహే
सूर्यपुत्राय धीमहि तन्नो सौर्ये प्रचोदयात्। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। ఓం శాంతి శాంతి శాంతి. వస్తే ఈ శని సహస్రనామ, శని అష్టోత్తరం, శని మంత్రం వీటిని చదివినను విన్నను ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది, శత్రుభయం కలుగుతుంది, ఆరోగ్య సిద్ధి కలుగుతుంది, శని అనుకూలంగా ఉంటాడు, శని దోషం నివర్తి అవుతుంది. కాబట్టి ఉదయం సాయంత్రం వీలైనప్పుడల్లా ఈ యొక్క స్తోత్రాలను విని ఆయురారోగ్య ఐశ్వర్యాభివృద్ధిని నొందాలని ఆకాంక్షిస్తూ స్వస్తి.